नमो नमः महोदय। नमो नमः महोदयः। नमः सर्वेभ्यः नमः। दर्शनाः तु जाताः, अतएव आरम्भः भवेत्। आं महोदय, इदानीं कुर्मः। अस्यां 10-रूपककक्षायां अद्य अहं मङ्गलाचरणं कर्तुं श्रीमतीः मोनिका कुमारी महोदयाः निवेदयामि। एताः महोदयाः गतवर्षे एव विनोबाभावे विश्वविद्यालयतः स्नातकोत्तरं कृतवती अस्ति। पुनः सम्प्रति हजारीबागतः एव कुतश्चित् महाविद्यालयात् शिक्षाशास्त्रीं कुर्वत्यः सन्ति सम्प्रति। इदानीं निवेदयामि। सर्वेभ्यः गुरुभ्यः नमो नमः। शान्ताकारं भुजङ्गशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगमयं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं। धन्यवादः। इदानीं अस्याः 10-रूपककक्षायाः आरम्भे अहं आचार्यान् महोदयान् अद्यतनव्याख्यानस्य कृते सादरं निवेदयामि। महोदयाः। धन्यवादः। मङ्गलाचरणं सम्यक् एव आसीत्, परन्तु भवती पुनः एकवारं सम्यक् रूपेण इदमेव मङ्गलाचरणं कस्मिन्नपि अन्यस्मिन् दिवसे प्रस्तोष्यति। इदमेव मङ्गलाचरणं, यतोहि यत्र तत्र उच्चारणे अथवा कुत्रापि अन्यत्रापि अशुद्धयः आसन्। भवतु सम्प्रति नायकानां ये गुणाः भवन्ति तेषां विवेचनं जायमानमासीत्। 8 गुणाः नायकस्य उक्ताः सन्ति। कस्मिन्नपि दिवसे मया उक्तमासीत् यत् मम कार्यम् अस्ति कालिदास विषये, कालिदास साहित्य एवं कला इति रूपेण अस्य 4 एव खण्डाः प्रकाशिताः अभवन्। वस्तुतः अत्र 4 जनाः संयुक्ताः आसन्। अस्माकं लक्ष्यमासीत् यत् 10 खण्डेषु एषः ग्रन्थः प्रकाशितः भवेत्। तत्र अस्माभिः 10 खण्डेषु किं किं भविष्यति तस्य निर्धारणं कृतमासीत्। तत्र मत्तः वर्या एका देहली विश्वविद्यालये आसीत् प्रोफेसर सुषमा कुलश्रेष्ठ महोदया। सा एव कथयतु यत् अस्माकं निर्देशिका आसीत्। तत्र सा आसीत् अहमासम्, पुनश्च दम्पती आस्ताम् इलाहाबादतः डॉक्टर आनंद कुमार श्रीवास्तव, तस्य पत्नी डॉक्टर उर्मिला श्रीवास्तव च। सम्प्रति विगत वर्ष पर्यन्तं द्वावपि इलाहाबादस्य महाविद्यालयद्वये प्रधानाचार्यरूपेण आस्ताम्। अधुना प्राप्तावकाशः। तर्हि 4 मिलित्वा अस्य लेखनम् आरब्धवन्तः।
प्रायः 28 वर्ष पूर्वम् अस्माकं प्रथमा गोष्ठी अलाहाबाद मध्ये एव आसीत्। अलाहाबाद मध्ये एव अस्माकं प्रायः गोष्ठी भवति स्म, यतोहि तस्य भवनमपि अपि सुदीर्घम् आसीत्। श्रीवास्तव महोदयस्य पुनश्च द्वावपि तत्र निवसतः। देहलीतः सः आगच्छति स्म, अहम् इतः राञ्चीतः गच्छामि स्म। तदा तत्र 10 खण्डेषु मध्ये प्रथमः खण्डः, 10 खण्डेषु एषः एव निर्णयः जातः आसीत् यत् पूर्वं शास्त्रीयपक्षाः भविष्यन्ति, तदनन्तरं तस्य प्रयोगः कालिदासस्य काव्येषु कथम् अस्ति इति रूपेण इदं महत् कार्यं भवेत्। पुनः अस्माभिः निर्णयः कृतः, सर्वे मिलित्वा एव निर्णयं कुर्वन्ति स्म यत् शास्त्रीयपक्षस्य लेखनम् अहं कुर्यामि, पुनश्च प्रायोगिक पक्षस्य अर्थात् कालिदासस्य सप्तसु काव्येषु मध्ये केन केन प्रकारेण ते अंशाः आगच्छन्ति तस्य विवेचनं ते करिष्यन्ति। तर्हि शास्त्रीयपक्षस्य लेखनं मम दायित्वमासीत्। प्रथमः खण्डः यः अस्ति सः अस्ति कालिदास साहित्य एवं कामकला नायक नायिका गुणालंकार। एषः ग्रन्थः प्रथमः। इत्थमेव ग्रन्थानाम् आकार प्रकारः इत्थमेव भवेत् इति अस्माकं कल्पना आसीत्। अग्रे ये खण्डाः सन्ति प्रकाशिताः तेपि इत्थमेव सन्ति। अस्तु, तर्हि प्रथमः खण्डः यः अस्ति तत्र नायक नायिका गुणालंकार एव तस्य शीर्षकः। अतः तत्र मया एते विषयाः विस्तरेण प्रतिपादिताः सन्ति। नायक नायिकयोः भेदनिरूपणं तत्र नास्ति, केवलं नायकेषु ये गुणाः भवन्ति अथवा नायिकासु ये अलङ्काराः भवन्ति तेषां विवेचनम्, अथवा नायकेषु ये अलङ्काराः भवन्ति तेषां विवेचनम् अत्र अस्माकं लक्ष्यमासीत्। 270 वर्षपूर्वम् अयं ग्रन्थः प्रकाशितः अभवत्। पुनश्च 28 वर्षपूर्वम् अस्य लेखनं जातम्। 27 वर्षपूर्वम् अस्य मुद्रणं जातम् आसीत्। तर्हि अत्र केन प्रकारेण किमस्ति तदेव अद्य वक्तुम् इच्छामि। अत्र हिन्दी भाषायाम् अस्ति, तथापि भवतु नाम मध्ये उद्धरणरूपेण एषः अंशः अस्ति, अत एव हिन्दी भाषायां भवेत्। अत्र मया कथं भूमिका लिखिता अस्ति तस्य कश्चित् अंशः केवलम् अत्र श्रावयितुम् इच्छामि। एतदर्थमपि श्रावयामि यत् भवन्तः अपि इत्थमेव भूमिका भागं कस्यापि ग्रन्थस्य लिखन्तु इति। प्रायः छात्राः अत्र सन्ति, ते शोधकार्यादिकमपि कुर्वन्ति। तर्हि केन प्रकारेण भूमिका भागः भवेत् तस्य
मानक रूपेण एषः विषयः भवितुम् अर्हति। विषयः अस्ति कालिदास साहित्य एवं कामकला इत्यस्य प्रथमः खण्डः नायक नायिका गुणालङ्कार। तत्र मया आरम्भे लिखितं धर्मार्थ कामेभ्यो नमः। इदं मङ्गलाचरणं मम नास्ति। वस्तुतः वात्स्यायनेन स्वकीये कामशास्त्रे प्रारम्भे एषः मंगलाचरण रूपेण स्थापितः। धर्मार्थ कामेभ्यो नमः। तर्हि अत्र मया भूमिकायाः नाम दत्तमस्ति विषयावतरणम्। कश्चित् अंशः अहम् अत्र अधुना स्थापयामि। महाकवि कालिदास विश्व साहित्य के उन कालजयी कवियों में एक है जिनकी रचनाओं का जितना अधिक अनुशीलन किया जाए उसमें से उतने ही अधिक सार तत्व की प्राप्ति होगी। कोई भी कवि तभी कालजयी होने की योग्यता प्राप्त कर पाता है जब उसके काव्य प्रत्येक काल के समाज के साथ अपने प्रतिपाद्य के माध्यम से उससे संपृक्त होने में समर्थ हो पाते हैं। इस दृष्टि से विचार करने पर महाकवि कालिदास समाज के प्रत्येक वर्ग से जुड़े हुए प्रतीत होते हैं। यद्यपि संस्कृत साहित्य में कालिदास की रचनाओं से बढ़कर पांडित्यपूर्ण तथा वैचित्र्यपूर्ण रचनाएं प्राप्त होती हैं, किंतु कालिदास की रचनाओं को जैसा समादर समाज में प्राप्त है वह समादर अन्य किसी को आज तक प्राप्त नहीं हो सका है। संपूर्ण संस्कृत साहित्य विश्व मानव के सामने उच्च आदर्शों को स्थापित करने के लिए मार्ग निर्देशित करने में अपनी बराबरी नहीं रखता है और महाकवि कालिदास की सभी रचनाएं इस दृष्टि से मानवों के लिए उच्च आदर्शों की स्थापना हेतु सतत प्रयत्नशील दिखती है। ऐसा मया एव लिखितः अस्ति। वस्तुतः अहं यदा लेखनं करोमि, निबन्धः भवेत्, ग्रन्थः भवेत् अथवा किञ्चित्, तर्हि तदर्थम् अहम् अध्ययनं बहु करोमि। पूर्वम् अध्ययनं करणीयं तस्य विषयस्य, तदनन्तरं तद्विषये चिन्तनं मननं भवेत्, तदनन्तरं स्वाध्यायोऽध्येतव्यः मन्तव्यः निदिध्यासनम्। इत्थम् अधीतिबोधाचरण प्रचारणै इति यथा श्रीहर्षेण उक्तमस्ति। अतएव लेखनं साक्षात् न भवेत्, लेखनात् पूर्वम् अध्ययनं सर्वाधिकम् आवश्यकमस्ति। अध्ययनं जातं तदा मनसि कल्पनारूपेण भवेत्, अथवा इदमपि भवेत् यत् ते अंशाः बिन्दुरूपेण लेखनीयाः। येषां प्रयोगः मूललेखने भविष्यति। अतएव पॉइंट वाइज तस्य स्थापनम् आवश्यकं भवति। तर्हि इत्थं कृत्वा तदनन्तरं लेखनं भवेत्। मम प्रायः लेखनम् इत्थमेव भवति यत् एकवारमेव लिखामि, पुनः तत्र संशोधनं प्रायः न करोमि। एकवारं लिखामि, तदनन्तरं द्वितीयवारं पठामि, तदा प्रतीयते यत् सत् ठीक उचितमेव अस्ति। तृतीयवारं यदा पठामि तदा प्रतीयते यत् सत्यं सम्यक् एव अस्ति, अत्र परिवर्तनस्य आवश्यकता नास्ति। इत्थं मया अधुना पर्यन्तं शोधप्रबन्धानामपि
रचना इत्थमेव कृता अस्ति। अस्यापि लेखनम् एकवारमेव मया कृतम् आसीत्। अस्तु, इत्थमेव भवन्तः अपि लेखनं कुर्युः। लेखनं बहु महत्वपूर्णम् अस्ति। अहं स्वजीवने निरन्तरं किमपि लिखितवान् अस्मि। मम निर्देशने 30 छात्राः शोधकार्यं कृतवन्तः। ते प्रायः आगत्य कथयन्ति यत् समयस्य अभावः, समयः न मिलति। अहं तेभ्यः कथयामि यत् रात्रौ 9वादनतः 11वादनपर्यन्तं सर्वेषां पार्श्वे समयः भवति। तस् पूर्वमेव भोजनादिकं भवेत्। तदनन्तरं 10वादने यदि शयनं करोति, 11वादने शयनं करोतु। अतएव 9वादनतः रात्रौ 11वादनपर्यन्तं यः समयः भवति सः समयः एतादृशः भवति यत्र प्रायः कोऽपि न आगच्छति, दूरवाण्यादिकम् अपि प्रायः न आगच्छति। तस्मिन् समये अध्ययनं करणीयम्। एषः मनसि निर्धारितः स्यात् यत् पृष्ठद्वयम् अहं प्रायः प्रतिदिनं लिखिष्यामि। न भवेत् एकस्यापि पृष्ठस्य लेखनं तदपि न जातम्, अध्ययनं तु भवेत्। तर्हि इत्थं निरन्तरता, लेखने निरन्तरता भवेत्। तदा भवन्तः द्रक्ष्यन्ति यत् केन प्रकारेण अहं किं किं न लिखितवान् अस्मि। तर्हि सर्वदैव पठनं लेखनं भवेत्। निरन्तरता मासम् अधीते कारक प्रकरणे उदाहरणरूपेण अस्ति कालात् प्रवृत्तं संयोगे इत्यत्र मासम् अधीते, अर्थात् मासपर्यन्तं निरन्तरम् अध्ययनं करोति। अतएव निरन्तरता आवश्यकी भवति। अस्तु, अग्रे किं लिखितमस्ति? कालिदास नीति शास्त्रीय ग्रंथों के रचयिता नहीं है, अपितु वे शुद्ध श्रृंगारी कवि हैं। फिर भी उन्होंने समाज को व्यवस्थित जीवन शैली की सीख देने का सफल प्रयास किया है। कालिदास के सामान्य पाठक को उनके श्रृंगार में उत्कटता का अवश्य बोध होता है, किंतु उन्होंने उस उत्कट श्रृंगारमयता में ही मानवों के लिए जिस सुव्यवस्थित जीवन दर्शन का संदेश दिया है वह अन्यत्र दुर्लभ ही है। उन्होंने अपने काव्यों के माध्यम से जीवन में काम के महत्व को उजागर किया है, किंतु वे काम में उच्छृंखलता को सर्वथा ध्येय समझते हैं। उनके काव्यों के अध्ययन से हमें विविध प्रकार के संदेश प्राप्त होते हैं, जिनमें उनका यह एक बहुत बड़ा संदेश है कि जीवन में कामोपभोग किया जाए, किंतु उसमें उच्छृंखलता नहीं आनी चाहिए। अभिज्ञान शाकुंतल की नायिका शकुंतला सामाजिक प्रचलन के विरुद्ध गांधर्व रीति से दुष्यंत से विवाह कर लेती है और उसे इस उच्छृंखलता के लिए वियोग व्यथा को सहना पड़ता है और बाद में तपस्या से शुद्ध होकर वह अपने प्रिय को पुनः पाने में सफल हो पाती है। यही स्थिति कालिदास की प्रायः अनेक नायिकाओं तथा नायकों के साथ है। चाहे वह मालविका और अग्निमित्र हो, यक्ष और यक्षिणी हो, पुरुरवा और उर्वशी हो अथवा पार्वती हो, सबको किसी न किसी रूप में समाज विरुद्ध कार्य करने के कारण अथवा समाज में प्रतिष्ठा को प्राप्त करने के लिए प्रायश्चित्त करना पड़ता है अथवा तपस्या करनी पड़ती है। इस रूप में कालिदास ने प्रकारांतर से समाज को यह उपदिष्ट करना चाहा है कि शुद्ध सात्विक प्रेम के माध्यम से ही
व्यक्ति समाज के योग्य हो पाता है। ऊपरी तौर पर भले ही कालिदास की कृतियों पर उत्कट श्रृंगारिकता का दोषारोपण कर दिया जाए, किंतु गंभीरता से विचार करने पर जो गूढ़ तत्व परिलक्षित होता है वह है कि मनुष्य को समाज के अनुरूप आचरण करते हुए कामोपभोग करना चाहिए। उनकी प्राय सभी कृतियां इसी तथ्य का प्रतिपादन करने वाली हैं और इस दृष्टि से उनकी कृतियों के विस्तृत कामशास्त्रीय अध्ययन के बिना उनके संदेश को जान पाना संभव नहीं है। तदनंतरं मया लिखितमस्ति यत् केन प्रकारेण धर्मार्थ काम मोक्ष रूपा पुरुषार्था भवन्ति तेषां पुरुषार्थानां कथं जीवने महत्त्वमस्ति। चत्वारः आश्रमाः ये उक्ताः सन्ति तेषामपि विवेचनं तत्र अस्ति। अन्ते एतत् सर्वं लिखित्वा अन्ते यः अंशः अस्ति तमेव अद्य श्रावयितुम् इच्छामि। यतोहि नायक-नायिकानां गुणालङ्काराणां विवेचनम् अस्ति। परन्तु एषः एव विषयः अस्माकं 10 रूपके विवेच्य अस्ति। परंतु यहाँ एक प्रश्न उत्पन्न होता है कि क्या किसी भी श्रृंगार रस वाले काव्य में नायिकाओं में ही विशेष गुणों को विद्यमान रहना चाहिए? नायकों के लिए किसी प्रकार के गुणों की आवश्यकता नहीं है। नहीं, किसी भी अच्छे काव्य में जिस तरह नायिकाओं को विविध गुणों से युक्त दिखाया जाता है, उसी तरह से नायकों को भी विविध गुणों से युक्त प्रदर्शित किया जाता है। हाँ, यह बात सही है कि परस्पर इनके विभिन्न गुण एक दूसरे से पृथक भी हो सकते हैं। पुरुष और नारी की शारीरिक बनावट में भिन्नता होती है, अतः इस कारण भी इनके गुण या धर्म भिन्न भिन्न होते हैं। परंतु कई गुण ऐसे भी हैं जो नायक तथा नायिकाओं दोनों में विद्यमान रहते हैं। हाँ, ऐसे गुण निश्चित रूप से नायिकाओं में विशेष रूप से पुष्टि पाते हैं और नायकों में वे गुण उतने स्पष्ट नहीं रहते हैं। नायिकाओं के अंदर रहने वाले गुण उनको अलंकृत करते हैं, इसी कारण उन्हें अधिकांश नाट्यशास्त्री अथवा काव्यशास्त्री स्त्रियों के अलंकार के रूप में अभिहित करते हैं। ऐसे भी अनेक अलंकार होते हैं जो पुरुषों के लिए भी अलंकार स्वरूप होते हैं। उन्हें स्त्रियों के अतिरिक्त पुरुषों के अलंकार के रूप में भी स्वीकार किया जाता है। परंतु निश्चित रूप से उनमें से कुछ अलंकार ऐसे भी हैं जो केवल स्त्रियों में ही प्राप्त हो सकते हैं। इसी तरह पुरुषों में रहने वाले कुछ ऐसे गुण होते हैं जिनकी अवस्थिति हमें स्त्रियों में प्राप्त नहीं होती। कामशास्त्री आचार्य भिक्षु पद्मश्री के द्वारा जिन 16 भागों को संभोग की भूमिका के रूप में नायिका की श्रृंगार चेष्टा परिगणित किया गया है, वे ही नाट्यशास्त्रियों तथा काव्यशास्त्रियों के द्वारा प्रतिपादित नायिका अलंकार है, जिनकी संख्या के विषय में शास्त्रकारों में मतभेद भी है। कई आचार्यों ने स्त्रियों के इन विविध अलंकारों में से कुछ को नायकों का भी अलंकार माना है और नायकों के लिए कुछ अलग धर्मों को परिगणित करते हुए उन्हें नायकों का गुण माना है। इन गुणों तथा अलंकारों के पार्थक्य आदि का विस्तार से आगे के अध्यायों में विवेचन होगा। अस्तु, अधुना यह विषय अस्माकम् अस्ति सहस्ति नायकानां सात्विकगुणाः। सः एव विषयः प्रथमे परिच्छेदे विवेचितः अस्ति। द्वितीय पुष्परूपेण विषयावतरणं प्रथम पुष्पम् आसीत्, द्वितीय पुष्परूपेण अत्र अस्ति। तत्र केन प्रकारेण आरम्भः अस्ति नायक के सात्विक गुण। अत्र श्रूपक द्वारा केवलं तु नास्ति, अन्येषु काव्यशास्त्रीय ग्रंथेषु यत् विवेचनम् अस्ति नायकानां गुणदृष्ट्या तेषां विवेचनम् अस्ति। अतएव तत् दृष्ट्या अत्र पूर्व भूमिका रूपेण अस्ति। शास्त्रकारों ने नायक के कुछ गुणों का उल्लेख किया है
जिन्हें सात्विक गुण कहा जाता है। अत्रापि सात्विक गुणा उक्ता सन्ति। आचार्य भरत के अनुसार सत्व समाहित मन में उत्पन्न होता है। समाहित मन अर्थात यस्मिन् से समाधि शब्द योगस्य अष्टांगे समाधि यह शब्द अस्ति। तत्र समाधि अर्थात समाहित चित्तत्वा। तर्हि समाहित मन में उत्पन्न होता है यह सात्विक भाव। मन की समाधि, ये भरत का कहना है, मन की समाधि अवस्था में ही सत्व की निष्पत्ति होती है। सह लिखति नाट्यशास्त्रे सह लिखति सत्वम नाम मनः प्रभवम तच्च समाहित मनस्त्वादुच्यते मनसः समाधौ सत्व निष्पत्तिर्भवति। ऐसा भरत लिखति। सत्व को आचार्य भरत ने अव्यक्त रूप माना है, जो रसों तथा भावों को उचित रीति से रोमांच अश्रु आदि के द्वारा भावाश्रित होकर अभिव्यक्त भी करता है। अव्यक्त रूपम सत्वम ही विज्ञेयम भाव संश्रयम यथा स्थान रसोपेतम रोमांचास्रादिभिर्गुणैः अस्रम आसु। तर्हि इत्थं सात्विक गुणानां विषये भरतः किं कथयति। सत्व को परिभाषित करते हुए आचार्य धनिक ने कहा है, धनंजय से अनुज, कि दूसरे के हृदय में स्थित दुख और हर्ष की भावना में अंतःकरण का अत्यंत अनुकूल हो जाना सत्व है। 10 रूपके अस्ति परगत दुख हर्षादि भावनायाम अत्यंतानुकूलांतःकरणत्वं सत्वम। आचार्य विद्यानाथ भी प्रायः धनिक की बातों को स्वीकार करते हुए सत्व को परिभाषित करते हैं। प्रताप रुद्रीयस्य रचयिता अस्ति विद्यानाथ। परगत सुखादि भावनया भावितांतःकरणत्वं सत्वम। केवलं गुणाः न सन्ति एते, सात्विकाः गुणाः सन्ति। भोजराज ने श्रृंगार प्रकाश से भोजराज ने रज और तम से रहित मन को ही सत्व कहा है। रज और तम, रजोगुण और तमोगुण दोनों से रहित मन ही सत्व है। रजस्तमोभ्याम अस्पृष्टम मनः सत्वमिहोच्यते। श्रृंगार प्रकाशेन सरस्वती कंठाभरणे ऐसा उक्ति अस्ति। सरस्वती कंठाभरणम अपि तु तस्य अस्ति। शारदा तनय गुणों से अस्पृष्ट तथा निर्मल संस्कार वाले मन को सत्व कहा है। तादृगेव मनः सत्वं गुणैः अस्पृष्टमुच्यते। शारदा तनया भाव प्रकाशनस्य रचयिता अस्ति। तर्हि भाव प्रकाशने इत्थं सत्व विषये उक्तमस्ति। इस तरह प्राय सभी आचार्यों ने अंतःकरण की भावना विशेष को ही किसी न किसी रूप में सत्व की संज्ञा से अभिहित किया है। किंतु आचार्य हेमचंद्र काव्यानुशासनस्य रचयिता हेमचंद्र एव रामचंद्र गुणचंद्रयोः गुरुः आसीत्। हेमचंद्रः गुजरातस्य एतादृशः विद्वान् जातः अस्ति, यः विविध शास्त्राणां रचयिता अस्ति। सः अतीव उत्कृष्टः संभवतः यदि वयं वक्तुं शक्नुमः यत् गुजराते अद्यावधि शास्त्रकारेषु यः सर्वाधिकः विशिष्टः विद्वान् कः अभवत् तर्हि प्रथमतया हेमचन्द्रस्यैव नाम आगमिष्यति। तर्हि हेमचन्द्रः बहूनां ग्रन्थानां शास्त्राणां रचयिता अस्ति। बहवः तस्य शिष्याः आसन्। तर्हि आचार्य हेमचंद्र ने देह के विकारों से उत्पन्न भाव को ही सत्व कहा है। सत्वस्य प्रतिपादनं सः करोति यत् देह के विकारों से उत्पन्न भाव ही सत्व है। सत्वं देह विकारस्तस्मात् जातः सात्विकः गुणः। वस्तुतः मानसिक भावना को ही सत्व कहा जाना चाहिए। अतः हेमचंद्र का मत मान्य नहीं जान पड़ता है, क्योंकि आचार्यों ने नायक के जिन सात्विक गुणों का उल्लेख किया है प्राय वे सभी उसकी मानसिक स्थिति का ही द्योतन करने वाले हैं।
शोधकार्ये इत्थम् अपि प्रतिपादनं भवेत् यत् अहं यस्य प्रतिपादनं करोमि तदतिरिक्तं कोऽपि किम् उक्तवान् अस्ति तस्य खण्डनम् अपि अस्माभिः स्वकीये शोधकार्ये करणीयम्। अत्र अस्माभिः दृष्टमस्ति यत् भारतादयः सर्वेपि कथयन्ति यत् मनसः उद्भूतिः अस्ति सत्त्वं, परन्तु एषः किं कथयति देहस्य उद्भूतिं सत्त्वं स्वीकरोति, तत् उचितं न प्रतिभाति। वस्तुतः सत्त्वस्य सत्त्वगुणस्य प्राप्तिः अंतःकरणद्वारा मनसः द्वारा भवति, अतएव तस्य मतं सम्यक् न प्रतिभाति। अतः मया तस्य उल्लेखः कृतः यत् हेमचन्द्रस्य इदं मतं सम्यक् न प्रतिभाति। वस्तुतः अन्ये ये अलंकार शास्त्रिणः अभवन् तेषां यत् मतम् अस्ति तत् मतमेव उचितं प्रतीयते। इत्थमेव यदा शोधकार्यं भवेत् तत्र इत्थमेव प्रतिपादनं भवेत् यत् यत् प्रतिपाद्यम् अस्ति तत् विपरीतं यत् कोऽपि किमपि कथयति तस्य उल्लेखं कृत्वा तदनन्तरं तस्य खण्डनं करणीयम्। अस्तु, आचार्य भरत ने नायक के सात्विक गुणों की संख्या 8 मानी है। शोभा, विलास, माधुर्य, स्थैर्य, गांभीर्य, ललित, औदार्य और तेज। एतेव गुणाः 10 रूपके अपि सन्ति। शोभा, विलासो, माधुर्यं, स्थैर्यं, गांभीर्यमेव च ललितोदार्य तेजांसि सत्त्वभेदास्तु पौरुषा। इन्हीं गुणों को स्वीकार करते हुए आचार्य धनंजय ने लिखा है शोभा, विलासो, माधुर्यं, गांभीर्यं, स्थैर्य, तेजसि ललितोदार्य मित्यष्टौ सात्विकाः पौरुषाः गुणाः यस्य विवेचनं मधुना अस्माभिः क्रियते। तत्र गुणद्वयस्य विवेचनम् अस्माभिः कृतमस्ति, शोभाया विलासस्य च। आचार्य हेमचंद्र ने इन सात्विक गुणों का उल्लेख करते हुए कहा है शोभा, विलास, ललित, माधुर्य, स्थैर्य, गांभीर्य, औदार्य तेजांसि सत्त्वजास्तद्गुणा। सोऽपि हेमचन्द्रः अपि 8 गुणाः केवलं क्रमनिर्धारणे तत्र भेदः दृश्यते। आचार्य रामचंद्र पूर्णचंद्र ने भी इन्हें 8 गुणों को यथावत स्वीकार किया है। तेजो, विलासो, माधुर्यम एकदम तय गुणा। विश्वनाथ कविराज ने आचार्य धनंजय का ही पूर्णतः अनुसरण करते हुए नायक के 8 सात्विक गुणों का उल्लेख किया है। वे सात्विक के स्थान पर सत्वजा शब्द का प्रयोग करते हैं। सात्विक सत्वजा। भाव प्रकाशन शारदाता ने सात्विक गुणों को ही गात्रारंभानुभाव स्वीकार करते हुए इनका परिकरण करते हैं। सह सात्विक गुणा न सह कथयति यत् गात्रारंभानुभावास केवलं तत्र शब्द व्यापारः अस्ति, भिन्नता नास्ति। आचार्य शारदा तनय ने जिस धैर्य नामक सात्विक गुण का उल्लेख किया है उसे ही अन्य आचार्य स्थैर्य कहते हैं। नाट्य शास्त्र के कुछ संस्करणों में भी स्थैर्य की जगह धैर्य का उल्लेख हुआ है, किंतु ये दोनों शब्द पर्याय के रूप में उल्लिखित हुए हैं। तदनंतर शोभा केन प्रकारेण अस्ति शोभायां से किं किं के कथयन्ति तस्य विवेचनं विस्तरेण मया एकैकस्य शोभायां ये गुणाः सन्ति तेषां सर्वेषां विवेचनं मया सोदाहरणं कृतमस्ति। पुनः विलासस्य विलासविषये नाट्यशास्त्रे किमस्ति 10 रूपके यथा अस्माभिः पठितं गतिः सधैर्या दृष्टिश्च विलासे संस्थितं वचः। इत्थं तत्र विलासस्य अस्ति। तदनन्तरं माधुर्यस्य अस्ति। माधुर्ये 10 रूपके अस्ति श्लक्षो विकारो माधुर्यं संक्षोभे सुमहत्यपि। तत्र उक्तमस्ति श्लक्षो विकारो माधुर्यं। चिन्तयतु यत् 10 रूपके 10 रूपकस्य यः अंशः
अवशिष्टः आसीत् तस्य अधुना अध्ययनं भवति। तत्र 10 रूपके उक्तमस्ति श्लक्ष्णो विकारो माधुर्यं संक्षोभे सुमहत्यपि संक्षोभे महान् संक्षोभः आगतः अस्ति जीवने। एतादृशा अवसराः आगच्छन्ति येषां कल्पना अस्माभिः न कृता आसीत्, परन्तु जीवने तदपि भवति। सुख-दुःखयोः अनुभूतिः तु भवत्येव जीवने। तर्हि दुःखस्य एतादृशं दुःखम् आगमिष्यति अस्य कल्पना नासीत्, परन्तु तादृशं दुःखम् आगतम्। तर्हि एतस्मिन् विषये उक्तमस्ति सुमहत्यपि संक्षोभे महत् संक्षोभः आगतः तथापि श्लक्ष्णो विकारः श्लक्ष्णः अर्थात् किञ्चिन् मात्रायां मनुष्यः अस्ति, विकारः तु भविष्यत्येव, दुःखं तु भविष्यत्येव, परन्तु तदपि दुःखं बहिस्तात् न प्रतीयते। जनाः तस्य ज्ञानं तथा न करिष्यन्ति यथा सर्वे सामान्याः जनाः भवन्ति, तथा तादृशः यः सात्विकगुणयुक्तः भवति नायकः, तत्र श्लक्ष्णः विकारः किञ्चित् विकृतिः तु आगच्छति, परन्तु बहु सूक्ष्मरूपेण विकृतिः आगच्छति। तादृशः यः गुणः भवति सः माधुर्यम्। तर्हि श्लक्ष्णो विकारो माधुर्यं संक्षोभे सुमहत्यपि। अत्र मया लिखितमस्ति मानसिक क्षोभ के कारणों के रहते हुए भी जब नायक के मन में स्वस्थता और शांति बनी रहती है तो उसे माधुर्य नामक सात्विक गुण कहा जाता है। उदाहरण के लिए उदाहरणार्थं मया हनुमन् नाटकस्य उदाहरणं दत्तमस्ति। भवतु त्यजामि अधुना गाम्भीर्यं। 10 रूपके एते सर्वे सन्ति विषयाः तत्र द्रष्टुं शक्यते। तत्र गाम्भीर्यस्य लक्षणं 10 रूपके अस्ति गाम्भीर्यं यत् प्रभावेन विकारो नोपलक्ष्यते। विकारः आगतः, परन्तु गाम्भीर्यस्य प्रभावेन सः विकारः लक्षितः न भवति। तर्हि एतादृशः यः नायके सात्विकः गुणः भवति सः गाम्भीर्यम् इति उच्यते। गम्भीरता अत्र मया लिखितमस्ति हर्ष भय शोक क्रोध आदि भावावेशों के आने पर भी जब मुखाकृति पर किसी प्रकार का मानसिक विकार परिलक्षित नहीं होता है तो उसे गांभीर्य नामक सात्विक गुण कहा जाता है। अत्रापि उदाहरणं मया दत्तमस्ति महानाटकस्यैव आहूतस्याभिषेकाय विशिष्टस्य वनाय च न मया लक्षितस्तस्य स्वल्पोऽप्याकारविभवः। रामः अस्ति, अकस्मात् सः ज्ञातवान् यत् दशरथेन एतादृशः निर्णयः कृतः अस्ति यत् रामस्य राज्याभिषेकः भविष्यति। सः श्रुतवान्, परन्तु तस्य मुखे कोऽपि विशिष्टः भावः नागतः। तर्हि इत्थं गाम्भीर्यभावः रामे आसीत् इत्यस्य वर्णनं तत्र कृतमस्ति। अतएव राज्याभिषेक के लिए बुलाए गए राम में और फिर वन के लिए भेजे गए राम के मुख पर मैंने किसी प्रकार के विकार को नहीं देखा। पश्चात के बाद जब चतुर्थ वर्ष
गच्छेद् सः वनं गच्छेत् इति। पुनः स्थैर्यम् अथवा धैर्यं दशरूपके अस्ति। व्यवसायात् चलनं स्थैर्यं विघ्नकुलादपि। विघ्नकुलादपि विघ्नस्य कुलः अर्थात् समूहः। विघ्न समूहैः अपि आगते व्यवसायात् चलनं यत् कार्यमस्ति तेन कार्येण अचलनं तत् कार्यं बाधितं न भवति। एतादृशः यः गुणः भवति सः गुणः स्थैर्यम् इति अथवा धैर्यम्। विघ्न शब्दस्य उल्लेखः अत्र अस्ति। स्मरामि भर्तृहरे नीतिशतके एकः श्लोकः आगच्छति। प्रारभ्यते न खलु विघ्न भयेन नीचैः प्रारभ्य मध्यम जना विघ्नैः त्यजन्ति अविघ्नैः पुनः पुनरपि प्रतिहन्यमानाः प्रारब्धमुत्तम जनाः न परित्यजन्ति। स्मरणं किञ्चित् जातमस्ति। यदि कस्यापि स्मरणे स्यात् अयं श्लोकः तर्हि सः श्रावयतु। प्रारभ्यते न खलु विघ्नभयेन नीचैः। आं महोदय, प्रारभ्यते न खलु विघ्न भयेन नीचैः प्रारभ्य विघ्न विहिता विरमन्ति मध्याः। विरमन्ति मध्याः अविघ्नैः पुनः पुनरपि प्रतिहन्यमानाः प्रारब्धमुत्तम जनाः न परित्यजन्ति। आं महोदय। स्मरणं कारितवान्। तर्हि अत्र विघ्न शब्दस्य उल्लेखः अस्ति। विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः। विघ्नाः तु आगमिष्यन्ति। कार्यं यदि किमपि अस्ति तर्हि कार्ये विघ्नाः आगमिष्यन्ति, परन्तु विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः ये उत्तमजनाः भवन्ति ते तत् कार्यं न परित्यजन्ति। तर्हि इत्थम् एतादृशः यः गुणः भवति सः गुणः एव स्थैर्यं भवतु। तर्हि इत्थं पञ्चमः गुणः अस्ति स्थैर्यम्। षष्ठे ललितम्। दशरूपके एतस्मिन् विषये उक्तमस्ति। शृङ्गाराकारचेष्टात्मं सहजं ललितं मृदुः। शृङ्गाराकारचेष्टात्मं शृङ्गारस्य आकारं चेष्टात्मं शृङ्गारदृष्ट्या यः सामान्यतः किं भवति नायिका अस्माकं काव्येषु शृङ्गारी नायिका एव प्रायः प्रतिपादिताः। तर्हि अत्रापि एतादृशः एव उल्लेखः अस्ति यत् शृङ्गाराकारचेष्टात्वं शृङ्गारस्य चेष्टा या वारं वारम् आगच्छति तत्रापि सहजं मृदु सहजतया तेषां भावः अपि ते स्वीकुर्वन्ति। मृदुरूपेण ते तं भावं स्वीकुर्वन्ति। तर्हि एतादृशः यः गुणः भवति सः ललितम्। अर्थात् तत्र हर्षः मनसि आगच्छति, परन्तु सः हर्षः अपि बहिः न प्रकाश्यते। तादृशः गुणः यः भवति सः गुणः भवति ललितम्। अत्र मया लिखितम् अस्ति जहाँ बोलचाल तथा वेशभूषा में मधुरता हो। मया यत् लिखितमस्ति तत् बहूनां शास्त्राणां यः भावः अस्ति तस्य साररूपेण यत् अस्ति तस्य मया विवेचनं कृतमस्ति। जहाँ बोल
बोल चाल तथा वेशभूषा में मधुरता हो और श्रृंगार के अनुरूप चेष्टाएं की जाए, उस प्रकार के नायक के गुण को ललित नामक सात्विक गुण कहा जाता है। आचार्य भरत के अनुसार इस प्रकार के गुण में बुद्धि विलास की कोई आवश्यकता नहीं है और नायक का स्वभाव भी निर्विकार अथवा सुकुमार बना रहता है। इत्थं भरतेन अस्य विवेचनं बहु विस्तरेण कृतमस्ति। अस्तु, तर्हि एषः गुणः अस्ति ललितम् इति। अधुना सप्तमः गुणः अस्ति औदार्यम्। दशरूपके उक्तमस्ति अष्टगुणाः। प्रयोक्त्या जीवितात् दानम् औदार्यं सदुपग्रहः। प्रयोक्त्या आजीवितात् दानम् औदार्यं सदुपग्रहः। आजीवितात्, आसमुद्रात्, आहिमालयात्, आसमुद्रात् अर्थात समुद्र पर्यंतम, आहिमालयात् अर्थात हिमालय पर्यंतम, तथैव आजीवितात् अर्थात जीवन पर्यंतम। यः उत्कृष्टः जनः भवति सः आजीवनम् विशिष्टैः गुणैः युक्तः भवति। एतदर्थमेव दशरूपकारेण अत्र उक्तमस्ति आजीवितात्। प्रियोक्त्या, प्रिय उक्त्या, प्रियवचनैः, सत् उपग्रहः, सज्जनानाम् उपग्रहः यः करोति, सज्जनानाम् उपग्रहणं, सज्जनानां धारणं यः करोति जनः, पुनश्च दानं, दान भावना यस्मिन् भवति, तादृशः यः गुणः अस्ति सः गुणः औदार्यम् इति, उदारता इति, औदार्यम् इति गुणः भवति। इत्थं प्रयोक्त्या आजीवितात् जीवन पर्यन्तं प्रयोक्ते दानं, प्रियवचनं वदति, दानं करोति, सज्जनानाम् उपग्रहं करोति, सज्जनानां प्राप्तिं करोति, तादृशं यः भवति सः औदार्य गुणयुक्तः भवति इति। इत्थम् औदार्यमपि एकः गुणः। अत्र मया लिखितमस्ति स्वजन तथा परजन दोनों के प्रति दान की भावना एवं प्रिय भाषण तथा सबके प्रति उदार व्यवहार एवं समता के भाव को औदार्य नामक सात्विक गुण कहा जाता है। आचार्य धनंजय के अनुसार तो दूसरे के लिए अपने जीवन तक का दान कर देना औदार्य है। रामचंद्र तथा गुणचंद्र ने भी इसी भाव को स्वीकार करते हुए लिखा है कि शत्रु अथवा मित्र का प्राणपण से उपकार करना औदार्य है। औदार्यम शत्रु मित्राणाम प्रणीते नाप्युपग्रहः। उदाहरणार्थम मया लिखितमस्ति एषः इदमेव उदाहरणं दशरूपके अपि अस्ति। इदम् उदाहरणं पूर्वमपि आगतमस्ति। धीरोदात्तस्य उदाहरणरूपेण नागानन्दस्य उल्लेखः अस्ति। शिरामुखैः सन्दते एव रक्तमद्याभिदेहे मम मांसमस्ति, तृप्तिं न पश्यामि तवैव राव यातावत् किं भक्षणात्मं विरतो गणितम्। अस्य विवेचनं मया पूर्वं कृतमस्ति। अत्र किमस्ति? दान औदार्यम्। इत्थमेव विविधाः औदार्याः सन्ति, तेषां विवेचनं मया कृतमस्ति। अन्ते तेजः इति मया उक्तमासीत्। तेजः
तेजस् शब्दः अस्ति, मनः शब्दः अस्ति, मनः मनस् मनांसि, तेजः तेजसि तेजांसि, अतएव तत्र तेजसि समासे द्विवचन रूपेण आसीत्, अतएव तेजसि इति आसीत्। तर्हि तेजः तेजः इत्यत्र इत्यस्य विवेचनं दशरूपकारेण कृतमस्ति। अधिक्षेपाद्यसहनं तेजः प्राणात्ययेष्वपि, प्राणात्ययेष्वपि, प्राणानामपि स्थितिः शङ्कायां यदा आगच्छति, अधुना मम प्राणः, प्राणः इति शब्दः सर्वदैव बहुवचने, प्राणः न भवति। अस्माकं प्रायः सर्वासु भाषासु एतादृशाः प्रयोगाः भवन्ति येषां एकवचनं न भवति। यथा सेना शब्दः, सेना इत्यस्य एकवचने प्रयोगः न भवति, तथैव प्राणः प्राणः न भवति। तर्हि प्राणः, तर्हि प्राणः प्राणात्ययेष्वपि प्राणेषु अपि बाधा आगता अस्ति, अर्थात् अस्माकं प्राणाः गमिष्यन्ति, एतादृशी स्थितिः अपि आगच्छति, तदापि अधिक्षेपाद्यसहनम्, अधिक्षेपस्य असहनं, तस्य तत्र या बाधा आगच्छति तां बाधामपि सोढुं यः समर्थः भवति, तादृशः यः गुणः अस्ति सः गुणः तेजः। अत्र लिखितमस्ति मया, प्राणों पर संकट आ जाने पर भी शत्रु आदि के द्वारा किए हुए अपमान आदि को सहन नहीं करना तेज नामक न्याय का सात्विक गुण होता है। अच्छा, अधिक्षेपाद्यसहनम्, अधिक्षेप अर्थात अपमान, अपमानस्य सहनं न भवति, अपमानं न सह्यः भवति, तादृशः गुणः यः भवति सः अस्ति तेजः। इत्थम् अष्टौ गुणाः उक्ताः सन्ति। इत्थम् अष्टगुणानां विवेचनं दशरूपके यदस्ति तस्यैव विवेचनं मया अत्र सात्विकगुणानां विवेचनक्रमे उक्तमस्ति। अस्तु, तर्हि सात्विकगुणाः समाप्ताः। अधुना अग्रे अस्ति दशरूपके, तत्र दशरूपके अग्रे विवेचनमस्ति नायिकाभेदः। अहं नायिकाभेदं प्रायः त्यक्तुम् इच्छामि, तद्विषये यदि जिज्ञासा अस्ति तर्हि भवन्तः पठिष्यन्ति। अग्रे नायकानाम् अलङ्काराणां विवेचनमस्ति। अलङ्काराणां विवेचने किञ्चित् अहं वक्तुम् इच्छामि। अलङ्काराणां विवेचनम् अत्र मम ग्रन्थे अस्ति, तद्विषये स्वविवेचनं भविष्यति। यतोहि अद्य गुणानां विवेचनं क्रमे एव प्रायः समयः समाप्तः जायते। अलङ्काराणां विवेचनदृष्ट्या, नायिकानाम् अलङ्काराणां विवेचनदृष्ट्या यः विषयः अस्ति तस्य विवेचनं श्वः भविष्यति। नायिकानाम् अलङ्काराणां विवेचनं, नायिकानां भेद विवेचनम् अहं त्यजामि, परन्तु यदि भवन्तः कथयिष्यन्ति यत् न विवेचनं भवेदेव तर्हि करिष्यामि, अन्यथा अस्य आवश्यकता न प्रतीयते। अस्तु, अधुना यदि कोऽपि प्रश्नः स्यात्। नमो नमः आचार्य। रामचल कथयतु। अत्र धनञ्जयेन नायकस्य सात्विकगुणानां विवेचनं कृतवान्। अष्टधा किम् अग्रे यदा सात्विक शब्दः आगच्छति अग्रे तामसिकगुणाः राजसगुणाः इति अपि आगच्छति किम्? नहीं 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 नहीं, अरे सात्विकगुणाः नाटकेषु यदि नायकः अस्ति
सः तामसः राजस्मृतिः कथं युक्तः स्यात् तादृशस्य कल्पना अस्माकम् अतएव अग्रे भविष्यति यत् किं सर्वेपि नायकाः अहं पूर्वमेव उक्तवान् अस्मि यत् दशरूपकेषु अर्थात् दशप्रकारकेषु रूपकेषु मध्ये एतादृशमपि रूपकं भवति यत्र यः नायकः भवति सः सात्विकगुणैः युक्तः न भवति तर्हि कथं दशरूपकार केवलं सात्विकगुणानाम् एव चर्चा कृता अस्ति भवान् यथा पृष्टवान् सम्यक् एव अस्ति यत् लेखः भवेत् यतोहि घ्राणादिषु यः नायकः भवति सः तादृशः भवति परन्तु अन्यतया अत्र ये गुणाः उक्ताः सन्ति ते मुख्यतया ये नाटकानि यद् भवन्ति अर्थात् रूपकस्य प्रथमभेदः यत् नाटकमस्ति तद्दृष्ट्या एव प्रायः धनञ्जयेन कृतमस्ति। अस्तु एकः प्रश्नः अत्र सेना बहुवचने प्रयोगः भवति सेना शब्दस्य प्राणः अपि बहुवचने भवति किम्? हाँ प्राणः तु बहुवचने भवति तो प्राणः इति कथ्यते परन्तु अत्र सर्वे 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 जीव मध्ये भवति प्राणः तो पृथक् पृथक् भवति न तस्य सर्वेषु मध्ये प्राणः भवति तत्र प्राणशब्दः भिन्नः परन्तु मम अस्माकं पार्श्वे प्राणः अस्ति न कथयामः प्राणः सन्ति। एवं समीचीनम् इत्थं यदा कस्यापि जीवस्य कृते प्राणशब्दस्य उल्लेखः अस्ति तदा प्राणः इति परन्तु विविधेषु जीवेषु प्राणः एव भवति प्राणः न भवति तस्मिन् समये जातौ एकवचनम् इति जातौ एकवचनं सूत्रं न भविष्यति अत्र सामान्यरूपेण प्राणशब्दस्य उल्लेखः समीचीनम् अन्यः कोऽपि नमो नमः महोदय अहं पप्पू अस्मि बहु पूर्वतः एव मम जिज्ञासा आसीत् यत् आजीवनम् आदिनम् इत्येतेषां शब्दानां निर्माणं कथं भवति तर्हि अद्य भवद्भिरुक्तं तर्हि अहं प्रष्टुं पुनः इच्छामि यत् कथं भवति निर्माणम् आसमन्तात् जीवनम् आजीवनम् आ इत्यस्य अर्थः अस्ति समन्तात् तत्कालपर्यन्तम् आसमुद्रात् समुद्रपर्यन्तम् हिमालयात् हिमालयपर्यन्तम् तर्हि आजीवनम् जीवनपर्यन्तम् अभवत् आं महोदय तत् इत्यस्य आ भवति समासे एषः विषयः आगतः स्यात् स्मरणं जायते बहु सम्यक् एकः श्लोकः आ इत्यस्य प्रयोगे अस्ति अन्य कोऽपि मध्ये जनाः क्षीयमाणाः सन्ति सम्प्रति 12 एव सन्ति महोदय आसम् अधुना एव गच्छन्ति स्म 5 जनाः तु अधुना एव गतवन्तः तु 14 एव आसन् केवलम् अत्र तु आगच्छन्ति यत् कति जनाः सन्ति अहं श्रमं कृत्वा इत्थं वच्मि परन्तु
निःशुल्कं वच्मि तत्र श्रोतारः न सन्ति। यदि धनं देयं भवेत् तदा जनाः भविष्यन्ति, इत्थमपि भवति। अस्तु न, ये याताः किमपि प्रधार्य हृदये पूर्वं गता एव ते। चाणक्यः कथयति, ये गताः ते गताः, वयं किं कुर्मः। अस्तु, सत्यं शान्तिपाठः भवेत्। पप्पू महोदय। आं महोदय, ताः न सन्ति इदानीम्, अहमेव करोमि। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। नमो नमः महोदय, सर्वेभ्यः नमः। प्रणाम आचार्य। नमो नमः महोदय। नायिका भेदं त्यक्त्वा अग्रे पठामः। नायिकालङ्कार विषये किञ्चित् अस्ति लिखितः, तद्विषये विचारः। यत् बौद्धचिन्तनम् अस्ति उत्तमं, शोभनं। प्रणमामि।